सुरसैनिका। कामेश्वरास्त्र निर्दग्ध सभण्डासुरशून्यका। ब्रह्मोपेन्द्र महेन्द्रादिदेव संस्तुत वैभव। हर नेत्राग्नि सन्दग्ध काम सञ्जीवनौषधिः। श्रीमद्वाग्भवकूटैकस्वरूप मुख पङ्कज। कण्ठाधः कटिपर्यन्त मध्यकूटस्वरूपिणी। शक्तिकूटैकतापन्न कट्यधोभागधारिणी। मूलमन्त्रात्मिका मूलकूटत्रय कलेवरा। कुलामृतैकरसिका कुलसङ्केतपालिनी। कुलाङ्गना कुलान्तस्था कौलिनी कुलयोगिनी। अकुला समयान्तस्था समयाचार तत्परा। मूलाधारैकनिलया ब्रह्मग्रन्थिविभेदिनी। मणिपूरान्तरुदिता विष्णुग्रन्थिविभेदिनी। आज्ञाचक्रान्तरा।